ईएम आकाशवाणी। संप्रति वार्ताः श्रूयन्ताम्। प्रवाचकः सुरेश चंद शर्मा। अथ वार्ताः। राजस्थान प्रदेशे विधानसभा निर्वाचनाय प्रचारक्रमः गतदिने समाप्तं गतः। प्रचारक्रमस्य अन्तिमे दिने प्रमुखाणां राजनीतिकदलानां शीर्षनेतारः जनसभाः सम्बोधितवन्तः। भाजपादलस्य वरिष्ठो नेता प्रधानमन्त्री नरेन्द्रमोदी गतदिने राजसमन्द जनपदस्य देवगढ़क्षेत्रे एकां नैर्वाचनिकीं जनसभां सम्बोधितवान्। अपरत्र भाजपादलस्य नेता केन्द्रीयः गृहमन्त्री अमितशाहः गतदिने जयपुरे वार्ताहरसभां सम्बोधितवान्। वसुन्धराराजे गजेन्द्रसिंह शेखावतः नैके नेतारश्च मार्गीय वैभवयात्रां कृतवन्तरः। एतदन्तरा निर्वाचन विभागेन श्वः समायोक्ष्यमाणाय निर्वाचनाय सर्वाः सज्जाः सम्पूरिताः। प्रदेशस्य एकोनद्विशतम् आसन्देषु समायोक्ष्यमाणाय निर्वाचनाय अद्य प्रातःकालादेव मतदानदलानि स्वस्वक्षेत्रेषु प्रापणाय सज्जितानि। उत्तरप्रदेशस्य मथुरानगरे समायोजिते परमभक्त्याः मीराबाई देव्याः जन्मोत्सव समारोहे प्रधानमन्त्री श्रीनरेन्द्रमोदी भागं गृहीतवान्। अवधेयं यत् मीराबाई वर्या षोडश शताब्दस्य सुप्रसिद्धा भक्ति काव्यधारायाः कवयित्री आसीत्। तस्याः पञ्चविंशत्यधिक पञ्चशततमं जन्मोत्सवञ्च सम्प्रति परिपाल्यते। कृष्णभक्त्याः जन्मोत्सव कार्यक्रमाः आवर्षं प्रचलिष्यन्ति। आयोज्यमानेऽस्मिन् कार्यक्रमे मथुरायाः सांसदः श्रीमती हेमा मालिनी एकां नृत्यनाटिकामपि प्रस्तुतवती। एतस्मिन् कार्यक्रमे प्रधानमन्त्री श्रीनरेन्द्रमोदी प्रोक्तवान् यत् देशः सम्प्रति परतन्त्रतायाः मानसिकतां परित्यज्य गौरवभावनया सह अग्रे संवर्धते। उपराष्ट्रपतिः जगदीप धनकड़ः अद्य गुजरातस्य गांधीनगरे महात्मा मन्दिरे वैश्विक व्यावसायिक लेखाकार सम्मेलनस्य उद्घाटनं विधास्यति। पञ्चविंशति देशानां प्रायशः चतुःसहस्राधिकाः प्रतिनिधयः एतस्मिन् त्रिदिवसीय सम्मेलने भागं भजिष्यन्ति। एतस्मिन् सम्मेलने वैश्विक स्तरे आर्थिक व्यवसाय विभिन्न क्षेत्रेषु चर्चा सम्भाव्यते। उद्घाटन सत्रे वाणिज्योद्योग मंत्री पीयूष गोयलः, आईसीएआईए इत्यस्य अध्यक्षः अनिकेत सुनील तलाटी, नैके गणमान्याश्चापि समुपस्थिताः भविष्यन्ति। त्रिदिवसीय कार्यक्रमे एतस्मिन् त्रिंशदधिकानि आर्थिक व्यवसाय क्षेत्र सम्बद्धानि ज्ञानवर्धक सत्राणि समायोजयिष्यन्ते। उत्तराखण्डस्य उत्तरकाश्यां निर्माणाधीनायां सिल्क्यारा सुरंग्याम् अवरुद्धान् एकचत्वारिंशत् श्रमिकान् सुरक्षितरूपेण निष्कासयितुम् आपदुद्धार कार्याणि अन्तिमे चरणे सन्ति। वार्ताहरं सम्बोधयन् राष्ट्रियापत्मोचनबलस्य महानिदेशकः अतुलकरवालः प्रोक्तवान् यत् दलमिदं सज्जितं वर्तते। आशास्ति यत् श्रमिकाः शीघ्रमेव सुरंग्याः बहिः आगमिष्यन्ति। प्रधानमन्त्री नरेन्द्रमोदी राज्यस्य मुख्यमन्त्रिणा पुष्कर सिंह धामिना सह संवादं विहितवान्। सहैव श्रीमोदी साहाय्योद्धार कार्याणां विषयमपि श्रुतवान्। दिल्ली प्रदेशस्य शिक्षा निदेशालयस्य संस्कृत भारत्याश्च संयुक्त तत्वावधाने दिल्ली प्रदेशस्य संस्कृत शिक्षकेभ्यः समायोज्यमानस्य प्रथम चक्रीय प्रशिक्षण सत्रस्य समापन सत्रम् अद्य भविता। एतस्मिन् प्रथम चक्रीय प्रशिक्षण कार्यक्रमे त्रिजनपदानां प्रायशः षड्शतं शिक्षकाः भागं भजन्तः सन्ति। अवधेयं यत् अग्रिम द्विमासयोः दिल्लीस्थस्य सर्वेषां संस्कृत शिक्षकाणां प्रशिक्षण प्रक्रिया सम्पादयिष्यन्ते। अन्ते च क्रीडा वार्तासु विंशतिः प्रतिविंशतिः क्रिकेट क्रीडायाः पञ्च क्रीडात्मक श्रृंखलायाः प्रथमे द्वन्द्वे गतरात्रौ भारतेन ऑस्ट्रेलिया दलं द्विस्थोब पुरस्सरं पराजितम्। द्वितीया स्पर्धा रविवासरे तिरुवनन्तपुरम नगरे समायोजयिष्यते। इति वार्ताः।